श्रीसरस्वती स्तोत्रम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां। रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदाम्बरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदाम्बरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापशाम्यां च। संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदाम्बरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्या पुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च। वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदाम्बरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदाम्बरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलम्। वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदाम्बरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलम्। वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च। वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वति नमोऽस्तु ते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वति नमोऽस्तु ते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकोटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतिस्थाम्बां लयलास्य सुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वरसुस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याः कृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहम्। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। श्री सद्गुरु श्री त्यागराज स्वामिनः शिष्यया भक्तया पुष्पया कृतं श्री सरस्वती स्तोत्रम्। श्री सरस्वत्यार्पणमस्तु। ॐ श्री सरस्वत्यै नमः।